महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं ह्यः अक्षुपत्यादिभ्यश्च इति सूत्रं वयं पठितवन्तः। तत्र उक्तवान् अश्वपत्यादिगणविषयेपि प्रतिपादितवान्। अश्वपत्यादिगणे ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः अण् प्रत्ययः भवति इति अस्माकं ह्यः प्रतिपादनम् अभवत्। तत्र काचन कश्चन भवताम् उत्साहः बहु आनन्दितः आनन्दः जातः ह्यः गणे। केचन तत्र पुनः अग्रिमचर्चाः तत्र कृतवन्तः। सुदर्शनः कमपि प्रश्नम् उन्नीतवान्, तद् मम पुरतः दृश्यते इदानीम्। अहं तद् गणम् उद्घाटितवान्। तत्र गाणपत्यः इति प्रयोगविषये काचित् चर्चा आसीत्। निमिषद्वयेन तस्य विवरणं कृत्वा अहम् अग्रे गच्छामि। गाणपत्यः इति गणपतेः अपत्यम् इत्यर्थे गाणपतम् इत्येव रूपं भवति। तत्र सन्देहः लेशोऽपि न। तत्र अण्प्रत्ययः यस्य हस्यापि भवन्तः मैक् म्यूट् कुर्वन्ति, येषां गृहे ध्वनिः अस्ति ते कृपया मैक् म्यूट् कुर्वन्तु। भवन्तः वीडियो आन् मध्ये स्थापयितुं शक्नुवन्ति यदि भवतां नेट्वर्क् प्राब्लम् नास्ति चेत्। अहमपि भवतां सुन्दराणि मुखानि द्रष्टुं शक्नोमि। मम असुन्दरं मुखं भवन्तः अपि द्रष्टुं शक्नुवन्ति। अपरन्तु आडियो अपि यदि यदि आडियो अपि मम आवश्यकं भवति। अहं ह्यः अपि यत् सूचितवान्, यत्र नेट् प्राब्लम् नास्ति तत्र भवन्तः वीडियो आडियो आन् एव स्थापयन्तु, तेन किञ्चित् इण्ट्राक्षन् कर्तुं। सः हर्षः अपि आगन्तुं न शक्नोति, तस्य मेसेज् आगतं किं जातम् इति। एतत् द्वयं किञ्चित् अहं भवतां पुरतः निवेदनमस्ति। येषां नेट्वर्क् समस्या, कारणं भाषणं नास्ति, एषः वर्गः, वर्गे तु इण्टराक्षन् भवितव्यं भवति। तर्हि भवतां प्रतिक्रियाः मयापि ज्ञातव्याः। तेन कारणेन किञ्चित् वर्गं प्रति आगच्छन्ति इव प्रातःकाले किञ्चित् वस्त्रधारणादिकं कृत्वा किञ्चित् सिद्धतां कृत्वा उपविशतु, तर्हि चिन्ता न भवति। अन्यथा किं भवति, श्वः अन्तर्मुखाः न भवन्तु इति मम एकं निवेदनं, भवता इच्छा। तर्हि विषयः एषः गाणपतम् इत्यत्र अहम् उक्तवान्, केषाञ्चन केषाञ्चन मते केषाञ्चन मते किमस्ति, गाणपत्यः इत्यपि प्रयोगः दृश्यते इति सिद्धान्तकौमुदीकारः तत्र प्रतिपादितवान्। परन्तु तद् अशुद्धमस्ति, तथा प्रयोगः न भवति इति आचार्यः तत्र प्रतिपादितवान्। तदेव गाणपत्योपन्त्रः इति तु प्रामादिकमेव। तर्हि कमपि अपरं रूपं दर्शयित्वा कुत्रचित् सिद्धान्तकौमुद्याः सुदर्शनः तत्र पृष्टवान् गाणपत्यः इति रूपं दृश्यते इति। गाणपत्यः इति रूपं तु भवत्येव, तत्र ममापि संशयः नास्ति। परन्तु मम विषयः भिन्नः। गाणपतम् इति अपत्य तत्र अपत्यार्थे गाणपतम् इति रूपं भवति। तदनन्तरं पुनः स्त्रीत्वविवक्षायां ङीप् प्रत्ययः भा ङीषु प्रत्ययः इति मन्ये इति सूत्रेण गाणपति इति रूपं भवति। तस्य बहुवचने गाणपत्यः इति रूपं भवति। तद्भिन्नं रूपं तदेतेन सह कोऽपि सम्बन्धः नास्ति। मम विषयः मूलविषयः तद्धितप्रकरणविषयः। तत्र गाणपत्यः इति प्रामादिकमेव इति भवतां पुस्तके दृश्यते।
श्रूयते वा? आम अद्य अहं न जानामि मम अत्र बहु एतद् नेटवर्क प्रॉब्लम बहु अधिकं चलति अहं न जानामि अहं प्रयत्नं करोमि एक निमेषः एक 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 अपरम अपरम एकं करोमि एक निमेषः किञ्चित् एक क्षणं तिष्ठताम् एक क्षणं अहं वदामि इदानीम् आगमिष्यामि एक निमेषः तर्हि तर्हि गणपत्यः इति तत्र गणपतेः गणपतेः एकनिमेषः अहं किञ्चित् मम कनेक्षन् चेञ्ज् करोमि एकनिमेषः पश्यामः गणपतेः अपत्यम् इत्यर्थे ण्यप्रत्ययः न भवति इति कथनस्य आशयः तत्र गणपत्यः इति यद् रूपं दृश्यते तत्तु प्रथम एकवचनस्य रूपमस्ति गणपत्यः इति तत्र प्रामादिकम् इत्युक्तम् अर्थात् ण्यप्रत्ययः भूत्वा गणपत्यः इति रूपं न भवति स्त्रीलिङ्गे गणपतम् इति शब्दात् स्त्रीलिङ्गे बहुवचने प्रथमा बहुवचने गणपत्यः इति रूपं तु भवितुम् अर्हति परन्तु एतादृशरूपं गणपत्यः मन्त्रः इत्यत्र यत् प्रथम एकवचनस्य तदा ण्यप्रत्ययान्तरूपं तु न भवति इति तस्य आशयः इति एतस्मिन् विषये चर्चा अत्र समाप्ता इति मन्ये पुनः वयम् अग्रे गच्छामः तर्हि भवता उक्तं रूपं तु सत्यमेव परन्तु तद् भिन्न अर्थे अस्ति भिन्नप्रत्ययान्त अण्प्रत्ययान्तः एव सः शब्दः न तु ण्यप्रत्ययान्तः इति अस्मिन् विषये विवरणं समाप्तम् अनन्तरं अग्रिमविषयं प्रति वयं गच्छामः तर्हि तत्र मया एकं सूत्रं पूर्वम् उक्तम् आसीत् तद् अनन्तरं वदामि इति किति च इति सूत्रं प्रति वयं गच्छामः इदानीं स्क्रीन् स्क्रीन् भवान् निरञ्जन भवान् सर्वदा एवं करोति भवान् स्क्रीन् शेर् मह्यं ददातु न सर्वं पूर्वमेव किञ्चित् एतत् सर्वं कृत्वा स्थापयतु डिसेबल्ड् अस्ति अत्र अस्तु भवान् करोतु शीघ्रम् अहम् अग्रे वदामि भवतां हस्ते पुस्तकं स्यात् दृष्टं बालमनोरमाः भवतां हस्ते स्यात् अहं पुनरेकवारं केचन नवीनाः दृश्यन्ते तेषां कृतेपि सूचनां ददामि यदि भवन्तः इच्छन्ति तद्गणे भवताम् ईमेल् ऐ डी प्रेषयति तद् वयं तत् पुस्तकम् एतत् पुस्तकं यदहम् अत्र डिस्प्ले करोमि तं पुस्तकम् अहं तत्र प्रेषयितुं शक्नोमि अन्यथा निरञ्जनः वा कोऽपि वा प्रेषयेत् एतेषां सर्वेषां हस्ते तत् पुस्तकम् अस्ति सो किति च इति सूत्रम् एतस्य सूत्रस्य अग्रिमं सूत्रं कस्य तद्धितेषु अचामादेः इति सूत्रानन्तरं सूत्रमस्ति किति च इति सूत्रमपि सेम् अहं पूर्वमेव सूचितवान् सामान्यतः तद्धितरूपेषु आदिवृद्धिः भवति अर्थात् प्रथमस्वरस्य वृद्धिः भवत्येव सामान्यतः तस्य कृते सूत्रद्वयम् एकं तु तद्धितेषु अचामादेः इति अर्थात् तत्र ञित् प्रत्यये परे एकवारं वयं तस्य अर्थं स्मरामः तद्धितेषु अचामादेः इत्यस्य ञित् प्रत्यये परे ञित् प्रत्यये च परे किं भवति ञित् एतद्वयं तद्धितप्रत्यये परे तद्धिते ञिति ञिति च किं भवति परे अचाम् आदेः अचः वृद्धिः स्यात् अर्थात् तस्मिन् पदे अङ्गे ये स्वराः सन्ति तेषु प्रथमस्वरस्य वृद्धिः भवति इत्यर्थः तदेव अचाम् आदेः अचः वृद्धिः स्यात् इति उक्तम् अग्रिमं सूत्रमस्ति समाननियमः केवलं ञित् ञित् इति प्रत्यय परे इत्यस्य स्थाने कित् प्रत्यये परे इति भवति तस्य अर्थः तदेव किति च चकारग्रहणेन अन्य सर्वम् अत्र अनुवर्तते किम् अनुवर्तते तत्र तद्धिते इति अनुवर्तते परे इति अनुवर्तते अचाम् आदेः अचः वृद्धिः स्यात् यद् पूर्णम् अत्र अनुवर्तते किति च इति सूत्रे तद्धितेष्वचामादेः
इति सूत्रम् अनुवर्तते अचः इति अनुवर्तते अचोजिणिति इति सूत्रं मया उक्तम् अचः इति अनुवर्तते मृजुर्वृद्धिः इति सूत्रात् वृद्धिः इति अनुवर्तते अङ्गस्य इति अधिकारः तर्हि अङ्गाधिकारे अस्ति तर्हि सूत्रस्य अर्थः भवति किति तद्धिते च परे अचाम आदेहे अचः वृद्धिः स्यात् इति सूत्रार्थः कथं सूत्रार्थस्य स्वल्पः तत्र दत्तः अस्ति इति च इत्यस्य अचाम आदेहे अचः वृद्धिः स्यात् तथेति तथेति इत्यस्य अर्थः अचाम आदेहे अचः वृद्धिरित्यर्थः तत्र वस्तुतः एतस्य सूत्रस्य इदानीं सत्वरम् अत्र एतदनन्तरं सत्वरम् एतस्य उपयोगिता नास्ति अग्रे भविष्यति परन्तु अग्रे भविष्यति इति कृत्वा अत्रैव आचार्यः समानः सन्दर्भः इति कृत्वा अत्र उक्तवान् अन्यथा तु सत्वरम् इदानीं वयं दृष्टवन्तः तद्धितेषु अचामादेः इति सूत्रस्यैव अत्र अपेक्षा आसीत् किति च इति सूत्रं तु किञ्चित् अग्रे अस्ति आवश्यकता परन्तु किमर्थं दत्तमिति तत्र मनोरमाकारः प्रतिपादयति इदं सूत्रं प्रकृत अनुपयुक्तमपि व्याख्यासौकर्याय इह उपन्यस्तम् इति उक्तवान् अर्थात् व्याख्यासौकर्याय कारणं भिन्नभिन्नस्थाने करोति चेत् पुनः व्याख्याने कष्टं भवेत् इति कृत्वा आचार्यः किं कृतवान् समानस्वभावसूत्रमस्ति इति कृत्वा तद्धितेषु अचामादेः इति उत्तरसूत्ररूपेण किति च इति सूत्रमपि तत्र योजितवान् इति तस्य उदाहरणानि अन्यत्र भवन्ति तद् वयं यदा वयं तत्र ककार इत् प्रत्ययः यत्र भवति तत्र पश्यामः तर्हि इदानीं सामान्यं नियमं वयं चिन्तयामः तद्धितप्रत्ययेषु यदि ञकारः इत् भवति ञित् भवति तादृशप्रत्ययः परे भवति चेत् आदिवृद्धिः भवति नकारः इत् भवति तादृशप्रत्ययः परे भवति चेत् इत् भवति आदिवृद्धिः भवति ककारः इत् भवति ककारः इत् भवति चेत् तत्रापि किं भवति आदिवृद्धिः भवति इति नियमानां वयं किञ्चित् स्मरणं कुर्मः एतेषां नियमानां सामान्यतः सर्वत्र प्रवृत्ति भवति अत्र अग्रे सर्वत्र एतेषां नियमानां प्रवृत्ति भवति एतद् अत्यन्तं महत्त्वपूर्णसूत्रद्वयं तद्धितेषु अचामादेः अनन्तरं किति च इति सूत्रद्वयम् अत्यन्तं महत्त्वपूर्णम् अग्रे वयम् अग्रे गच्छामः किति च इति सूत्रस्य यदा सन्दर्भम् अहं तस्य उदाहरणं वदामि किति च इति सूत्रानन्तरं दृश्यते अश्वपतेः अपत्यादि आश्वपतम् इति वयं तद्ध्यः कृतवन्तः भवतां गणे तस्य प्रक्रिया दृष्टा दत्ता अस्ति अद्य अपि वयं यदा तत् पश्यामः तेषाम् उदाहरणानां किञ्चित् एवं तस्य प्रक्रियाः गणे स्थापयितुं वयं प्रयत्नं कुर्मः केचन मम छात्राः कुर्वन्ति गाणपत्योमन्त्रः इति तु प्रामादिकमेव तस्मिन् विषये अग्रे गच्छामः अग्रिमं सूत्रम् दित्यादित्यादित्यपत्युत्तरपाण्यः इति सूत्रम् सूत्रमेकवारम् उच्चारणं कुर्वन्तु एकवारं भवन्तः पठन्ति चेत् आनन्दः दित्यादित्यपत्युत्तरपदाण्यः इति सूत्रम् कथमस्ति आदित्यपत्युत्तरपदाण्यः इति सूत्रम् दिति अदिति आदित्य इति शब्दत्रयं किं किम् अस्ति तत्र दित्यादित्यादित्यपत्युत्तरपदादिति एकं पदमस्ति वस्तुतः एकं पदमस्ति तद् एकं पदम् अर्थात् दित्ति अतिथि आदित्य तथा पति उत्तरपद इति पत्युत्तरपद किं किम् अस्ति दिति अतिथि आदित्य एतेभ्यः इत्यर्थः तदेव एतेभ्यः इत्यर्थः तत्र भवन्तः एतद् द्रष्टुं शक्नुवन्ति पश्यतु दित्यादित्यादित्य दिति अदिति आदित्य एतेभ्यः इत्यर्थः पत्युत्तरपदादिति पतिः उत्तरपदं यस्य तस्मादिति विग्रहः अर्थात् पत्युत्तरपदम् इति शब्दस्य विग्रहं वदति पतिः उत्तरपदं यस्य तस्मादिति विग्रहः इति तर्हि एतेभ्यः दिति
अदिति आदित्य दित्यादिभ्यः पत्युत्तरपदाद् च प्राग्दीव्यतीयेषु अर्थेषु किं भवति न्यः स्यात् इति उक्तम् इति दित्यादिभ्यः इत्युक्ते शब्दत्रयं किं किम् इति अदिति आदित्य तदनन्तरं पुनः किमस्ति पत्युत्तरपदम् अर्थात् यस्य शब्दस्य उत्तरपदं पतिः इति अस्ति तत् पत्युत्तरपदम् इति अस्ति तद्विग्रहवाक्यम् अहं दर्शितवान् पतिः पतिः उत्तरपदं यस्य इति तस्मादिति पत्युत्तरपदं पदाच्च प्राग्दीव्यतीयेषु अर्थेषु प्राग्दीव्यतीयेषु अर्थेषु ह्यः अपि मया उक्तं प्राग्दीव्यतीय अर्थाः अस्माकं गणेऽपि स्थापिताः सन्ति तस्य आपत्यं तेन रक्तं रागात् सास्य देवता तस्य समूहः अथवा तदधीते तद्वेद अथवा तेन निर्वृत्तं तस्य निवासः इत्यादि सर्व अर्थाः प्राग्दीव्यतीय अर्थाः तेषु अर्थेषु ण्यः स्यात् ण्यः इति प्रत्ययः स्यात् ण्यः इति प्रत्ययः स्यात् अनन्तरं तत्र इतोपि एका सूचना दत्ता अणो अपवादः इति अणः अपवादः अणः अपवादः इत्युक्ते पूर्वोक्त प्राग्दीव्यतीय प्राग्दीव्यतीय अण् इति वयं पूर्वम् उक्तवन्तः प्राग्दीव्यतो अण् इति सूत्रेण सामान्यरूपेण अण् प्रत्ययः विहितः तस्य अण् प्रत्ययस्य किं भवति अपवादः इति विशेषविहितत्वादिति पश्यतु अणः अपवादः इति किमर्थं विशेषविहितत्वात् तत्पूर्वमेव अहम् उक्तवान् यत्र विशेषतया प्रत्ययाः उक्ताः न सन्ति तत्र अण् प्रत्ययः यत्र विशेषरूपेण उच्यते तत्र तु ये अपवादप्रत्ययाः भवन्ति ते एव भवन्ति इति अर्थात् ण्यप्रत्ययः इति वस्तुतः अण् प्रत्ययस्य अपवादप्रत्ययः कस्य अण् प्रत्ययस्य अपवादप्रत्ययः प्राग्दीव्यतो अण् इति सूत्रे यद् अण् प्रत्ययः उक्तः तस्य अपवादः एषः तर्हि अत्र यदि यत्र यत्र उत्सर्गः अपवादः भवति तत्र सर्वत्र अपवादम् उत्सर्ग अपवादप्रत्ययः उत्सर्गं बाधते इति स्पष्टम् अर्थात् तेन कारणेन अत्र अणः अपवादः ण्यप्रत्ययः भवति इदानीं वयं तत्र तस्य कानिचन उदाहरणानि सन्ति तानि उदाहरणानि वयं पश्यामः तत्र प्रथममस्ति दैत्यः इति शब्दः दैत्यः इति शब्दः प्रथमः शब्दः दैत्य इति शब्दः दैत्य इति शब्दस्य किमस्ति तत्र दिति दिति इति मूलशब्दः दितेः अपत्यम् इति भवति दितेः अपत्यम् इत्यर्थे काचित् तस्याः सन्तानम् इत्यर्थे दितेः अपत्यम् इत्यर्थे अर्थात् षष्ट्यन्तशब्दः दितेः दिति ङस् इति प्रत्ययः भवति तत्र दितेः अपत्यम् इति सामान्यतः तत्र प्रत्ययस्य तु लोपः भवति सर्वत्र तस्मिन् विषये अहं प्राथमिकः विषयः तत्पूर्वमेव अहम् उक्तवान् तत्र तत्र यद् मूलप्रातिपदिकं भवति तस्मादेव प्रत्ययाः भवन्ति इति तत्र या विभक्ति भवति सामर्थ्यमस्ति परिनिष्ठितं रूपमस्ति दितेः इति परन्तु दितेः इति रूपात् प्रत्ययः न भवति प्रत्ययः तु परिनिष्ठितरूपस्य या प्रकृतिः भवति प्रातिपदिकं भवति तस्मात् भवति तेन दिति इति शब्दात् दिति इति शब्दात् किं भवति दिति इति शब्दात् प्रत्ययः भवति तर्हि तत्र कः प्रत्ययः ण्यप्रत्ययः भवति ण्यप्रत्ययः भवति ण्यप्रत्ययः भवति चेत् किं भवति कथं भवति दिति ण्य इति भवति दिति ण्य इति भवति ण्य इति प्रत्यये णकारः अस्ति णकारः अस्ति णकारस्य इत्संज्ञा भवति णकारस्य तु इत्संज्ञा भवति भवन्तः जानन्ति प्राथमिकः विषयः केन सूत्रेण तत्र प्रत्ययस्य इत्संज्ञा भवति तत्र न प्रत्ययस्य णकारस्य तत्र किं भवति तत्र ण इत्यस्य इत्संज्ञा तस्य लोपः इति लोपः भवति तर्हि अवशिष्यते य
इति प्रत्ययः सो भवन्तः यदा यत्र नकारः इति भवति यत्र ञकारः इति भवति यत्र ककारः इति भवति तदा एव मनसि स्थापयतु इदानीम् आदिवृद्धि तर्हि अत्र नकारः अस्ति णित् अस्ति णित् अस्ति चेत् आदिवृद्धि भवति तर्हि द्वितीय इति भवति द्वितीय द्वितीया इति भवतां हस्ते पुस्तकं स्यात् भवन्तः नोट् कर्तुं शक्नुवन्ति द्वितीया इति स्थिते पुनः तत्र किं भवति द्वितीया इति स्थिते तत्र तद्धितेषु अचामादेः इति आदिवृद्धिः भवति तद्धितेषु अचामादेः इति आदिवृद्धिः भवति तर्हि इकारस्य वृद्धिः भवति चेत् ऐ सो दै इति भवति दैत्य इति शब्दः भवति द्विति द्विति य तदनन्तरं दैति य अनन्तरं भवन्तः जानन्ति वयं ह्यः अपि दृष्टवन्तः यस्येति च इति सूत्रेण तत्र किं भवति यस्येति च इति सूत्रेण तत्र ईकारस्य लोपः भवति ईकारस्य लोपः भवति तर्हि दैत् दैत्य इति शब्दः दैत्य दैत्य इति रूपं भवति तदनन्तरं दैत्य इति प्रातिपदिकम् इदानीं राइट दैत्य इति प्रातिपदिकं तस्मात् पुनः किं भवति सुप्रत्ययः भवति प्रथम एकवचने पुल्लिङ्गे सुप्रत्ययः भवति तस्य ऋत्वविसर्गे दैत्यः इति रूपं भवति सामान्यनियमः दैत्यः इति रूपं भवति तर्हि दिदेः अपत्यम् इत्यर्थे दैत्यः पुनः एवमेव समानमेव अग्रे अस्ति तद् भवन्तः अपि कर्तुं शक्नुवन्ति कथमस्ति अग्रिमं रूपं किमस्ति ससजुषोरुः सर्वं त्यजतु तत्सर्वम् अभवत् तत्सर्वं भवन्तः जानन्ति तद् तावदहं न वदामि इदानीं तत्र सकारस्य ऋत्वं भवति विसर्गः भवति तत्सर्वं सर्वे जानन्ति इति मन्ये यदि न जानन्ति तर्हि अनन्तरं पृच्छतु अग्रे अदिति अदिति इति शब्दः अदितिशब्दात् कथं भवति किञ्चित् प्रतिपादयतु अदितेः अपत्यं पुमान् इति भवति अदितेः अपत्यं पुमान् इत्यर्थे अदिति अनन्तरं प्रत्ययः ण्य तर्हि नकारस्य अदितीय पश्यतु अत्रापि आदिवृद्धिः भवति तर्हि अदिति किं भवति अकारस्य वृद्धिः भवति ममैव ध्वनिः मह्यं श्रूयते आदिति आदिति अनन्तरं य आदिति य पुनः यस्येति च इति इकारस्य लोपः तर्हि आदित् य आदित्य इति शब्दः भवति आदित्य आदित्य इति स्पष्टं तत्र पुनः सुप्रत्यय ऋत्वे विसर्गे प्रथम प्रातिपदिकसंज्ञा प्रातिपदिकसंज्ञा विषयं वयं ह्यः उक्तवन्तः कृतद्विधसमासस्य सूत्रेण तत्र प्रातिपदिकसंज्ञा प्रथम एकवचनं एकवचने सुप्रत्ययः सुप्रत्ययस्य ऋत्वं तस्य विसर्गः आदित्यः इति पुनरपि अग्रिमं रूपमपि आदित्यः अस्ति अग्रिमं रूपमपि आदित्यः अस्ति तत् किमर्थम् इत्युक्ते आदित्यस्य अपत्यम् आदित्यस्य अपत्यं आदित्य इति अस्ति आदित्यस्य अपत्यम् इत्यर्थे अपि ण्यप्रत्ययः भवति आदित्यशब्दात् ण्य तत्र पश्यतु अत्र आदिवृद्धिविषयः नास्ति आदिवृद्धिः नास्ति कारणम् आदिवृद्धिः तथा अस्ति एव तर्हि तत्र किं भवति तत्र आदिवृद्धिः करोति चेदपि न करोति इति आदिवृद्धिः अस्ति परन्तु पूर्वमेव तदा वृद्धिशब्दः वृद्धिस्वरः वृद्धस्वरः अस्ति तत्र तेन कारणेन तत्र आदित्य इत्येव भवति तर्हि आदित्य य इति भवति आदित्य य इदानीं किं जातम् आदित्य य इत्यत्र तत्र आदित्य य इत्यत्र अकारस्य लोपः भवति तर्हि आदित्य यस्येति च आदित्य हलन्त आदित्य
य इति भवति तर्हि इदानीं यकारद्वयमस्ति इति भवन्तः लिखन्ति चेत् अवगन्तुं शक्नुवन्ति आदित्यस्य एकः यकारः तदनन्तरं प्रत्ययस्य अपरः यकारः इति यकारद्वयं दृश्यते राइट आदित्य इत्यत्र यकारः तदनन्तरं पुनः अपरः यकारः इति यकारद्वयं भवति तत्र एकः नियमः अस्ति एकं सूत्रमस्ति तत् पूर्वं वस्तुतः आगतमस्ति कोऽपि जानाति स्मरति सूत्रमस्ति तत्र हलो यमां यमि लोपः इत्युक्ते हलः परस्य यमः हलः यमि यमः लोपः अर्थात् हल हलन्त हल् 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 प्रत्यय हल् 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 वर्णाः हल् वर्णेभ्यः यदि यमवर्णाः परे भवन्ति माहेश्वरसूत्रं स्मरन्तु यमवर्णाः परे भवन्ति तर्हि तत्र यः तस्य यम यम वर्णस्य लोपः भवति अत्र पश्यतु त य य इति अन्ते आदित्यशब्दस्य तकारः यकारः अनन्तरं प्रत्ययस्य यकारः तर्हि एवं त य य इति अस्ति तर्हि तत्र पूर्वशब्दः हल् वर्णः अस्ति त हलः परस्य किं भवति पुनः द्वितीयवर्णः यम अस्ति तदनन्तरं पुनः य तदपि यम अस्ति तर्हि हल् तदनन्तरं यमवर्णः तदनन्तरं पुनः यमवर्णः तर्हि मध्ये यदि यमवर्णः भवति तस्य लोपः भवति हलः यमि परे यमः लोपः इति यमप्रत्याहारस्य वर्णस्य लोपः अत्र य तु स्पष्टमस्ति प्रथमः एव वर्णः यमप्रत्याहारे तेन कारणेन तत् स्पष्टं तत्र एकस्य यकारस्य लोपः भवति सौ कस्य यकारस्य लोपः भवति आदित्यशब्दे यः यकारः भवति तस्य लोपः भवति हलो यमां यमि लोपः इति सूत्रं तेन सूत्रेण यः इति प्रत्यय य इति तस्य लोपः भवति चेत् पुनरपि आदित्य इत्येव भवति तत्र आदित इति अभवत् पुनः आदित य आदित्य इति शब्दः भवति तर्हि तत्रापि पुनः समासे प्रातिपदिकसंज्ञा कृतन्तितसमासाश्च प्रातिपदिकसंज्ञा सुप्रत्ययः तदनन्तरं ऋत्वे विसर्गे आदित्यः इति तर्हि दितेः अपत्यं दैत्यः अदितेः अपत्यम् आदित्यः तदनन्तरं पुनः आदित्यस्य अपत्यमपि आदित्यः इति उदाहरणत्रयं वयं तत्र दृष्टवन्तः उत्तरपदस्यापि अस्माभिः एकम् उदाहरणं द्रष्टव्यमस्ति प्राजापत्यः इति उदाहरणं तत्र दत्तमस्ति किम् उदाहरणमस्ति प्राजापत्यः विग्रहवाक्यं कथं स्यात् प्रजापतेः अपत्यम् आम् प्रजापतेः अपत्यम् इति अस्ति किम् अस्ति प्रजापतेः अपत्यं प्रजापतेः अपत्यम् इत्यर्थे प्रजापतेः षष्टि प्रजापतेः नस् नस् इत्यस्य लुक्लोपः तर्हि प्रजापति प्रजापति इति अस्ति प्रजापति अनन्तरम् अनेन सूत्रेण ण्यप्रत्ययः प्रक्रिया तु पूर्वोक्तप्रकारेणैव किमपि विशिष्टं नास्ति प्रजापति प्लस् ण्य प्रजापति ण्य नकारस्य लोपः प्रजापति अ प्रजापतीय प्रजापतीय भवति चेत् तद्धितेषु अचामादेः इति आदिवृद्धि तर्हि प्राजापति इति रूपम् प्राजापति या प्राजापतीया इति स्थिते इकारस्य संज्ञालोपः इकारस्य यस्येति च इति सूत्रेण लोपः तर्हि प्राजापत् य प्राजापत्य इति रूपं भवति प्राजापत्य इति शब्दः प्राजापत्यशब्दात् पुनः किं भवति तत्र प्राजापत्यशब्दस्य पुल्लिङ्गरूपमस्ति पुल्लिङ्गरूपमस्ति इति कृत्वा तत्र सुप्रत्यये ऋत्वविसर्गे प्राजापत्यः इति रूपम् तर्हि एवं चत्वारि उदाहरणानि अस्माभिः एतस्य सूत्रस्य दृष्टानि दैत्यः आदित्यः पुनरादित्यः पुनः इदानीं प्राजापत्यः इति एतावन्ति उदाहरणानि एतस्य सन्ति वयम् अग्रे गच्छामः प्राजापत्यः तदनन्तरं काशिकायाम् एकं वाक्यमस्ति तद् वस्तुतः वार्तिकं नास्ति वार्तिकस्य तत्र वाक्यमस्ति यमाच्छ इति
यमाच इति वार्तिकम् वार्तिकम् न वाक्यम् यमात् च इति अस्ति यमात् च काशिकायाम् अस्ति भाष्ये नास्ति इदं वाक्यं भाष्ये कुत्रापि उक्तं नास्ति इत्युक्ते भाष्यानुकूलं वाक्यं नास्ति एतत् एतत् काशिकायां प्रतिपादितं काशिकायाम् उक्तं वाक्यं यमात् इति यमात् इत्यस्य अर्थः भवति तत्र यम इति शब्दात् किं भवति यम इति शब्दात् किं भवति तत्रापि एवं ण्यप्रत्ययः भवति इति एतस्य वाक्यस्य आशयः या यमाच्च इति यमाच्च तत्र यमशब्दादपि किं भवति इति यमशब्दादपि पूर्वोक्तप्रकारेण ण्यप्रत्ययः स्यात् इति तस्य वाक्यस्य अर्थः यमाच्च इति काशिकायां तर्हि तस्य आशयः स्पष्टः यमशब्दादपि ण्यप्रत्ययः भवति तर्हि यमशब्दादपि ण्यप्रत्ययः भवति चेत् कथं रूपं भवति पश्यतु याम्यः इति रूपं किं रूपम् अस्ति याम्यः याम्यः इति रूपम् इत्युक्ते तस्य अर्थः कः तदेव यमस्य अपत्यम् इत्यर्थे याम्यः इति शब्दः यमस्य अपत्यम् इत्यर्थे याम्यः इति शब्दः भवति तत्र प्रक्रिया तु समाना अस्ति यम यमाण्य यम आदिवृद्धि याम य अनन्तरं पुनः तत्र यस्य इति च इति अकारलोपः याम य याम्य इति शब्दः भवति याम्यः इति तत्र रूपं भवति पूर्वोक्तप्रकारेण तदेव भवन्तः अपि तद् द्रष्टुं शक्नुवन्ति तेन कारणेन अहं तद् अग्रे गच्छामि यमाच्च इति काशिकावचनमेतत् अग्रे एकं वार्ति यदा भवन्तः लघुसिद्धान्तकौमुदीं पठितवन्तः तर्हि भवन्तः ज्ञातुं शक्नुवन्ति बहूनि रूपाणि लघुसिद्धान्तकौमुद्यां न भवन्ति यदा उदाहरणमेतत् याम्यः इति तत्र नास्ति अग्रिमं वार्तिकं पश्यतु एतत् लघुसिद्धान्तकौमुद्यां नास्ति पृथिव्यां मध्ये न स्थापयतु कृपया स्पीकर् फोन् न स्थापयतु मम अधिकम् अधिकं ध्वनौ न स्थापयतु तद् मह्यं बहु अत्रैव आगच्छति ध्वनिः पृथिव्याः ज्ञायौ इति वार्तिकं तत्र पृथिवी इति शब्दः अपत्याद्यर्थे किं भवति अपत्यादि प्राग्दीव्यतीयेषु अर्थेषु किं भवति पृथिवी शब्दात् ज्ञ इति अन्य इति प्रत्ययद्वयं भवति इत्यर्थः एकदा ज्ञ अपि भवितुमर्हति किमपि भवितुमर्हति अन्य च बालमनोरमा पश्यतु दर्शयामि पश्यतु ञश्च अन्य च वक्तव्यौ इत्यर्थः पृथिव्याः ञश्च अन्य च वक्तव्यम् इत्यर्थः प्रत्ययद्वयं पृथिवी इति शब्दः पृथिवी इति शब्दात् अपत्यार्थे अथवा प्राग्दीव्यतीयेषु अर्थेषु किं भवति पृथिवी इति शब्दः तस्मात् प्राग्दीव्यतीयेषु अर्थेषु प्रत्ययद्वयं भवितुमर्हति एकं तु ञप्रत्ययः अपरं तु अञ्यति प्रत्ययः तेन कारणेन तत्र रूपद्वयं भवति किं किं रूपं भवति तत्र पश्यतु तत्र पार्थिवा इत्यपि रूपमस्ति पार्थिवी इत्यपि रूपमस्ति पार्थिवा पार्थिवी त्रिलिङ्गरूपाणि दत्तानि सन्ति अत्र तत्र पृथिव्याः पृथिव्याः अपत्यादि अर्थे रूपं स्त्रीलिङ्गरूपं दत्तमस्ति पृथिव्याः अपत्यादि प्राग्दीव्यतीयेषु अर्थेषु तत्र किं भवति पृथिवी इति शब्दः पृथिवी शब्दात् प्रत्ययः भवति ञ इति प्रत्ययः ञप्रत्ययः भवति चेत् तत्र वयं जानीमः पूर्वमेव चुटु इति सूत्रेण ञप्रत्ययस्य ञकारस्य लोपः भवति तर्हि तत्र अकारः अवशिष्यते पृथ्वी पृथिवी अ इति तिष्ठति पृथिवी अ तत्र पृथिवी आ इत्यत्र किं भवति तत्र इदानीं ञकारः इत् अस्ति तर्हि तद्धितेष्वचामादेः इति सूत्रेण आदिवृद्धि भवति आदिवृद्धि भवति चेत् आदिमस्वरः कः अस्ति अत्र पृथिवी शब्दे
प्रथम स्वरः ऋकारस्य वृद्धि भवति चेत् कथं भवति आर पार्थि आर इति तत्र उरण रपरः इति नियमः अतः ऋकारस्य यदि वृद्धि भवति चेत् आर इति भवति आर इति तत्र भवति ऋकारस्य वृद्धिः आर इति भवति तर्हि पार्थिव इति भवति किं भवति पार्थिव प्र किं भवति पार भवति तर्हि पार्थिव पार्थिवी किं भवति पार्थिवी अ इति भवति आदिवृत्ति पार्थिवी अ यस्यति च इति सूत्रेण यस्यति च इति सूत्रेण तत्र किं भवति यस्यति च इति सूत्रेण ईकारस्य लोपः भवति ईकारस्य लोपः भवति ईकारस्य लोपः भवति चेत् तत्र पार्थिव पार्थिव अ पार्थिव इति भवति पार्थिव अ पार्थिव इति भवति पार्थिव इति भवति चेत् परन्तु अत्र स्त्रीत्वविवक्षा अस्ति कारणम् अत्र स्त्रीलिङ्गशब्दः निर्दिष्टः तेन कारणेन अस्माभिः स्त्रीप्रत्ययः अपि अत्र योजनीयः तर्हि अत्र भवति अकारान्त अकारान्तशब्दः अस्ति अकारान्तशब्दः सामान्यतः तत्र किं भवति एकम् अट्टापु प्रत्ययः भवति टापु प्रत्ययः अजाद्यतष्टाप् इति टापु प्रत्ययः भवति तर्हि पार्थिवा इति भवति पार्थिवा इति तर्हि प्रक्रिया दीर्घा तर्हि पृथिवी पृथिवी ञकारस्य लोपः पृथिवी अ आदिवृद्धि तद्दिदेशजामादेः पार्थिव पार्थिवी अ अनन्तरं पुनः ईकारस्य यस्येति च इति लोपः पार्थिव अ पार्थिव स्त्रीत्वविवक्षायाम् अजाद्यतष्टाप् इति सूत्रेण तत्र टाप् प्रत्ययः भवति टकारपकारयोः लोपः आ भवति तर्हि पार्थिवा इति शब्दः तस्मात् इदानीं पार्थिवा इति प्रातिपदिकं कृतसमासः इति प्रातिपदिकसंज्ञा पुनः तदनन्तरं पुनः तत्र सुप्रत्ययः तत्र स्त्रीलिङ्गशब्दः अस्ति इति कृत्वा सुप्रत्ययस्य लुक् लोपः भवति केन सूत्रेण हल्ङ्याभ्यो दीर्घात्रेण तत्र सुप्रत्ययस्य लुक् लोपः भवति तर्हि तत्र एवं पार्थिवा इति एकं रूपं भवति अपरं रूपमस्ति तत्र पार्थिवी इति रूपमस्ति किं रूपमस्ति द्वितीयं रूपमस्ति पार्थिवी इति रूपमस्ति पार्थिवी इति रूपम् एवं भवति पार्थिवी इत्यस्य कथं भवति तत्र